नियतिकृत नियम रहितां लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। विरोधालंकारः प्रक्रान्तः वर्तते, प्रस्तुतः अस्ति। अस्य विरोधालंकारस्य सप्तभेदाः ये उदाहृताः, तेषाम् अभिप्रायः गतदिने प्रकटितः। अद्य शेषाः ये भेदाः सन्ति ते विचार्यन्ते। अत्र क्रियया सहजः विरोधः परिच्छेदातीतः इति तस्य उदाहरणं वर्तते। तत् उक्तम्। एवं विरोधस्य अष्टौ भेदाः प्रतिपादिताः भवन्ति। शेषौ द्वौ भेदौ स्तः, तौ अत्र विचार्येते। तत्र क्रियायाः द्रव्येन सह यः विरोधः, तस्य उदाहरणम् इदं पद्यं वर्तते। अयं वारामेको निलय इति रत्नाकर इति श्रितोऽस्माभिः तृष्णा तरलितमनोभिः जलनिधिः क एवं जानीते निजकरपुटीकोटरगतं क्षणादेनं ताम्यत् तिमिमकमापास्यति मुनिः। इदं पद्यं भल्लट कवि कृते भल्लट शतके वर्तते। अत्र वर्णितं वर्तते यत् केचन स्वतृष्णायाः शान्तये समुद्रं श्रितवन्तः, किन्तु यदा ते समुद्रं श्रितवन्तः तदैव अगस्त्यः मुनिः उपस्थितः समुद्रं पीतवान् च इति अस्य पद्यस्य वाच्यार्थः वर्तते। तत्र व्यङ्ग्यार्थः भवति यत् केचन तादृशं राजानं महान्तं राजानं स्वधनतृष्णायाः शान्तये श्रितवन्तः। यः राजा पश्चात् अत्यल्पबलेन शत्रुना पराजितः अभवत्, अतः धनाशया यं राजानं ते श्रितवन्तः स राजा निगृहीतः अल्पबलेन केनचित् शत्रुणा, अतः तेषां धनतृष्णा शांता न भवत्, शांता न जाता इति व्यंग्यार्थः वर्तते।
वाच्यार्थः अत्र उच्यते। आपास्यति सम्यक रूपेण पानं करिष्यति कः त मुनिः। कः एवं जानीते यत मुनिः अगस्त्यः क्षणात् एनं समुद्रम् आपास्यति समुद्रं धास्यति समुद्रस्य पानं करिष्यति इति कः जानीते अर्थात कश्चिदपि न जानीते क्षणात् क्षणेनैव एनं समुद्रं मुनिः पास्यति। कीदृशं तो निजकरपुटीकोटरगतं निजः स्वकीयः यः वर्तते करः अगस्त्यस्य यः वर्तते करः हस्तः तस्य हस्तस्य या पुटीगठ वर्तते करसंपुटं यत् वर्तते सैव वर्तते कोटरः तद्गतं समुद्रं पास्यति आपास्यति इति कह जानीते। तो करयोः पुटी वर्तते निजयोः स्वकीययोः करयोः हस्तयोः या पुटी वर्तते संपुटः तस्मिन् संपुट रूपे गर्ते स्थितम् एनं समुद्रं मुनिः आपास्यति। कीदृशं समुद्रं पुनः तत्ताम्यत्तिमिमकरं ताम्यन्तः सन्ति परस्पर साकांक्षाः सन्ति कि किं भविष्यति अस्माकं जीवनम् इति तमु आकांक्षायां धातुः वर्तते। तो ताम्यन्तः जीवनं प्रति साकांक्षाः अर्थात ग्लायन्तः तिमयः मत्स्याः मकराः नक्राश्च यस्मिन् सन्ति एतादृशं व्याकुलं समुद्रं मुनिः आपास्यति इति कह जानीते अर्थात कश्चिदपि न जानीते। अयं यः वर्तते जलनिधिः स जलनिधिः अस्माभिः श्रितः अस्माभिः आश्रितः। कीदृशैः अस्माभिः तो तृष्णा तरलितमनोभिः तृष्णया पिपासया तरलितं वर्तते चंचलं वर्तते मनः येषां तैः तृष्णा तरलितमनोभिः अस्माभिः अयं जलनिधिः आश्रितः। जलनिधेः आश्रयणे हेतुः वर्तते यत् अयं वाराम् एकः मुख्यः निलयः वर्तते। वारां जलानाम् एकः मुख्यः अयम् आधारः अस्ति। अत्र जलस्य कदाचिदपि क्षयः न भवितुम् अर्हति इति विचार्य तृष्णा तरलितमनोभिः अयं श्रितः। किंच तृष्णा पिपाशा जलस्यापि पानेच्छा वर्तते। तृष्णा इत्यनेन धनस्यापि
इच्छा वर्तते तो अयं समुद्रः रत्नानाम् आकरः वर्तते। अस्य समुद्रस्य जलनिधेः सेवनेन रत्नानि अपि अस्माभिः लप्स्यन्ते इति विचार्य धनाशातरलितमनोभिः एवं च जलपानेच्छातरलितमनोभिः अस्माभिः अयं जलनिधिः श्रितः सेवितः आश्रितः। किन्तु कः एवं जानीते यत एतादृशं ताम्यत्तिमिमकरं ताम्यन्तः ग्लायन्तः स्वस्वजीवितं प्रति साकाङ्क्षाः ये सन्ति तिमयः एतादृशाः तिमयः ताम्यन्तः यस्मिन् सन्ति एतादृशं येनं समुद्रं स्वकरसम्पुटस्य गर्ते कृत्वा अगस्त्यः मुनिः आपास्यति इति कश्चित् न जानाति। अयम् अस्य पद्यस्य अभिप्रायः वर्तते। अत्र विरोधालङ्कारः अस्ति। विरोधः पूर्वं प्रतीयते। अगस्त्यो मुनिः एकः मानवः वर्तते। एकेन मानवेन जलनिधेः पानं न संभवति। अतः मुनिपदवाच्यः यः एकः मुनिः अगस्त्यः यत्र मानवत्वं वर्तते, यः मानवः तेन मानवरूपेण द्रव्येण समुद्रकर्मकं पानं न संभवति। समुद्रकर्मकपाने एकस्य मनुष्यस्य कर्तृत्वं न संभवति। अतः अत्र मुनिरूपेण द्रव्येण पानक्रियायाः विरोधः वर्तते। तो क्रियायाः द्रव्येन सह अत्र विरोधः पूर्वं प्रतीयते, किन्तु एष विरोधः अत्र निवर्तते। यदा ज्ञायते यत् अगस्त्ये केवलं मनुष्यत्वं नास्ति, तपसः प्रभावः तत्र वर्तते। असौ न केवलः नरविशेषः अपितु तपः प्रभावातिशयः तत्र अस्ति। तपः प्रभावातिशय बलेन समुद्रपानम् अपि संभवति इति शास्त्रे पुराणादौ च प्रतिपादितं वर्तते। एवं अत्र पूर्वं विरोधः प्रतीयते, तदनन्तरं विरोधस्य परिहारः भवति। यदि अगस्त्ये मुनौ केवलं नरत्वं ज्ञायते तदा तु विरोधः प्रतीयते। नरेण जलधिकर्मकं पानं न संभवति। किन्तु यदा तस्मिन् अगस्त्यनाम्नि नरे ज्ञायते यत् असौ तु महातपस्वी, तो तपः प्रभावेन सर्वं सिद्ध्यति इति यदा पुराणादिवशात् ज्ञायते तदा स विरोधः निवर्तते। एवं जलधिकर्मक पानरूपायाः क्रियायाः मुनिरूपेण द्रव्येण
आपाततः विरोधः अत्र प्रतीयते। एवं एष विरोधः नवमः वर्तते। पुनः अन्तिमः दशमः यः वर्तते विरोधालङ्कारः। तस्य उदाहरणम् एवं दीयते यत्र एकस्य द्रव्यस्य अन्येन द्रव्येण सह विरोधः वर्णितः भवति। तत्र पद्यं वर्तते समदमतङ्गज मदजलनिष्यन्द तरङ्गिनी परिस्वङ्गात् क्षितितिलकत्वयि तटजुषि शङ्करचूडापगापि कालिन्दी। अत्र कश्चन चाटुकारः राजानं स्तौति। स वदति कि हे क्षितितिलक, क्षितेः पृथिव्याः तिलक आभूषणभूतः शिरोभूषणभूत हे राजन्, यदा त्वं कालिन्द्याः यमुनायाः यदा त्वं गङ्गायाः तटं प्राप्नोति यदा त्वं गङ्गायाः तटं प्राप्नोषि तदा गंगापि यमुना भवति। तो हे क्षिति तिलक, त्वयि तटजुषि सति तटं जुषते जः सेवते स तटजुट तस्मिन् त्वयि तटजुषि सति, अर्थात तटं प्रति आगते सति त्वयि शङ्करचूडापगा, शङ्करस्य शिवस्य या वर्तते चूडा शिखा जटासमूहः यः वर्तते तस्याः शङ्करचूडायाः या वर्तते आपगा। आपगा शब्दस्य अर्थः नदी। तो शङ्करचूडायाः या आपगा वर्तते नदी, नदी अपां समूहः आपम आपः अस्ति, तेन आपेन गच्छति, जलसमूहेन जलप्रवाहेन या गच्छति सा आपगा नदी उच्यते। तो शङ्करचूडापगा या वर्तते गंगा सा गंगा कालिंदी भवति, यमुना भवति। गंगायां यमुनात्वम् आगच्छति सा गंगा यमुना जायते। कथं? यदा त्वं गंगायाः तटं प्राप्नोषि तदा त्वया सह सेना अपि गच्छति। तस्यां सेनायां मदोन्मत्ताः गजाः सन्ति। तेषां गजानां गण्डस्थलात् मदजलानि निपतन्ति। मदजलानां प्रवाहेन एका मदजलनदी निर्मीयते। सा मदजलनदी यदा गंगायां पतति तदा गंगा कालिंदी भवति। मदजलं श्यामवर्णं भवति। तो मदजलधाराणां मदजलनद्याः गंगायां मेलनं भवति, येन गंगायाः शुभ्रम् अपि जलं श्यामवर्णं भवति। यमुनायाः जलं श्यामवर्णं भवति। गंगायाः जलं तत्र शुभ्रं श्वेतवर्णं भवति। किन्तु गंगायां यदा गजमदजलं निपतति तदा सा गंगा श्यामवर्णा जायते, येन अत्र कविना प्रतिपाद्यते शङ्करचूडापगा या वर्तते सा
कालिंदी भवति। समदाः मदेन सह ये वर्तन्ते ते समदाः ये मतंगजाः सन्ति। गजाः सन्ति। मतंगज शब्दस्य अर्थः गजः। तर्हि मदसहिताः ये मतंगजाः गजाः तेषां समदगजानां यानि सन्ति मदजलानि दानजलानि सन्ति तेषां मदजलानां ये प्रवाहाः सन्ति तेषां प्रवाहानां या तरंगिनी वर्तते तरंगिनी नदी वर्तते तस्याः तरंगिन्याः नद्याः परिस्वंगात् संपर्कात् संबंधात् संकरचूडापगापि कालिंदी भवति। अत्र कालिंदी पदम नदी विशेषस्य वाचकम्। अतः नदी विशेषः या यमुना वर्तते सा द्रव्यम् अस्ति। तत्र हि द्रव्यं नाम गुणाश्रयः द्रव्यं भवति। तर्हि यमुना द्रव्यं वर्तते। एवं संकरचूडापगा इत्यनेन गंगा बोध्यते। तो गंगा यमुना भवति इति बोधः भवति। गंगा यमुनया अभिन्ना भवति। कालिन्द्यभिन्ना संकरचूडापगा इति बोधः भवति। अनयोः अभेदान्वयः अत्र विरुद्धः वर्तते। द्वयोः द्रव्ययोः अत्र अभेदेन विशेष्य विशेषण भावः तत्र न संभवति। तो गंगा यमुनयोः द्रव्ययोः अत्र परस्परं विरोधः वर्तते इति विरोधः पूर्वम् आभासते। इत्थं विरोधः केवलं प्रतीयते तस्य निवृत्तिः अपि भवति। यदि कालिंदी पदस्य लक्षणया कालिंदी सदृशी भवति इत्यर्थः क्रियते। कालिंदीवत् श्यामवर्णा भवति इत्यर्थः क्रियते तर्हि स विरोधः निवर्तते। कालिंदी सदृशा भिन्ना वर्तते। शंकर चूडापगा इति अत्र लाक्षणिकः शाब्दबोधः यदा भवति तत्र विरोधः कश्चन नास्ति। तो कालिंदी पदस्य अत्र तत्सदृशे तदर्थ सदृशे अर्थात कालिंदीवत् श्यामा इति अर्थः यदि क्रियते तर्हि विरोधः निवर्तते। किंतु पूर्वं द्वयोः अभेदान्वयम् आश्रित्य विरोधः प्रतीयते। तत्र अभेदान्वयस्य अनुयोगिनी कालिंदी प्रतियोगिनी शंकरचूडापगाजा वर्तते। कालिंदी इत्यत्र कालिन्द्यभिन्ना शंकरचूडापगा इति बोधः भवति। तर्हि अभेदान्वयस्य यत्र प्रतियोगिनी भवति कालिंदी अनुयोगिनी भवति शंकरचूडापगा। तो कालिन्द्यभिन्ना शंकरचूडापगा। तो अस्य अन्वयस्य अनुयोगी पदार्थः यमुना कालिंदी अत्र
अभेदान्वयस्य प्रतियोगी पदार्थः यमुना, अनुयोगी पदार्थः शंकर चूड़ापगा गंगा वर्तते। अत्र द्वौ एतौ पदार्थौ द्रव्य रूपौ अनयोः द्रव्ययोः अभेदान्वये विरोधः प्रतीयते। अतः यत्र द्रव्येन द्रव्यस्य यः विरोधः तस्य उदाहरणं संगच्छते। इत्थं विरोधालंकारः 10 विधा भवति इति काव्यप्रकाशकृता प्रतिपादितम्। अग्रिमः अलंकारः वर्तते स्वभावोक्तिः। अस्य नाम वर्तते स्वभावस्य उक्तिः। यस्य कस्यचित् वस्तुनः यः स्वभावः भवति प्रकृति सिद्धः यः धर्मः भवति तस्य धर्मस्य उक्तिः वर्णनं स्वभावोक्तिः कथ्यते। एवं स्वभावस्य प्रकृतिसिद्धस्य धर्मस्य उक्तिः स्वभावोक्तिः इति स्वभावोक्ति नाम्नः अर्थः अस्ति। तस्य स्वभावोक्तेः अलङ्कारस्य लक्षणं क्रियते। स्वभावोक्तिस्तु डिम्बादेः स्वक्रियारूप वर्णनम्। अत्र डिम्बादेः स्वक्रियारूप वर्णनम् इति लक्षणम् अस्ति। स्वभावोक्तिः इति तु लक्ष्यपदं वर्तते। डिम्ब शब्दस्य अर्थः शिशुः भवति। तो डिम्बः आदिः यस्य तस्य पदार्थस्य डिम्बादेः शिशु प्रभृतेः आदिपदेन अत्र वर्णनीयः अन्योपि पदार्थः गृह्यते। आदिपदेन अन्येपि पदार्थाः यत्र गृहीताः तेन शिशुः भवतु। वर्णनीयः अन्यः पदार्थः यथा युवती वर्तते, कश्चन मुग्धः वर्तते, कश्चन कातरः भीरुः वर्तते, कश्चन शूरः वर्तते। एवं युवती मुग्ध कातर प्रभृतयः वर्णनीयाः ये केचनापि पदार्थाः सन्ति तेषां पदार्थानां या क्रिया वर्तते तेषां पदार्थानां यद् रूपं वर्तते तस्य तयोः क्रियारूपयोः वर्णनं स्वभावोक्तिः वर्तते। अत्र स्वक्रियारूप वर्णनम् अत्र क्रिया च रूपं च इति क्रियारूपे पुनः स्वे च इमे स्वकीये च इमे क्रियारूपे स्वक्रियारूपे तयोः स्वक्रियारूपयोः वर्णनं स्वभावोक्तिः अस्ति। अत्र प्रश्नः भवति स्वशब्दः अत्र आत्मीयपरः स्वकीयपरः संबंधबोधकः
स्वपदस्य अभावेपि डिम्बादेह क्रियारूप वर्णनम स्वभावोक्ति इति लक्षणम पर्यवसन्नं भवति। तर्हि स्वपद प्रयोगस्य किं रहस्यम्? अत्र स्वपदं किमर्थं प्रयुक्तं? स्वपदाभावेपि शिशुप्रभृतेः क्रियारूपयोः वर्णनं स्वभावोक्तिः इति लक्षणं पर्यवसन्नं भवति। तर्हि स्वशब्दोपादानस्य प्रयोजनं किं वर्तते इति प्रश्नः भवति। तस्य उत्तरं वृत्तौ दीयते। अत्र स्वयोः तदेकाश्रययोः। अत्र स्वपदेन अयम् अर्थः विवक्षितः यस्मिन् कस्मिंश्चिदपि पदार्थे एव या क्रिया भवति न तु पदार्थान्तरे। एवं यस्य कस्यचित् पदार्थस्यैव तद्रूपं भवति न तु अन्यस्य पदार्थस्य। तत्पदार्थगतस्य असाधारणस्य धर्मस्य वर्णनं स्वभावोक्तिः उच्यते। अत्र स्वपदेन एतदेव विवक्षितं कि कस्यचन डिम्बादि पदार्थस्य वर्णनीयस्य स्वकीयः एव तन्मात्र वृत्तिः एव क्रियारूपः धर्मः। एवं रूपरूपः धर्मः यः वर्तते तस्य एव वर्णनं स्वभावोक्ति भवति। अतएव उच्यते स्वयोः तदेकाश्रययोः। स एव डिम्बादिः एव आश्रयः ययोः तौ तदेकाश्रयौ तयोः तदेकाश्रययोः इत्यत्र एक शब्दः केवलार्थे प्रयुक्तः एवार्थे प्रयुक्तः। स एव केवलः आश्रयः भवति आधारः। ययोः तयोः क्रियारूपयोः वर्णनम् अत्र स्वभावोक्तिः वर्तते, न तु पदार्थनिष्ठस्य साधारणधर्मस्य वर्णनं स्वभावोक्तिः अस्ति। अतः अत्र स्वपदं प्रयुक्तं स्वपदेन असाधारणत्वं क्रियायां रूपे च विवक्षितं वर्तते। साधारण स्वभावस्य यत् वर्णनं तत् स्वभावोक्तिः नास्ति इति अभिप्रायः वर्तते। कारिकायां रूपपदं प्रयुक्तं तत्र रूपशब्देन कः अर्थः ग्राह्यः? तर्हि उक्तम् अत्र रूपशब्दः वर्णस्य नीलपीतादि रूपस्य वर्णस्य बोधकः वर्तते, एवं च संस्थानस्य बोधकः वर्तते रूपशब्दः। तो रूपशब्देन वर्णः विवक्षितः, संस्थानं च विवक्षितम्। अत्र संस्थान शब्दस्य अर्थः वर्तते अवयव सन्निवेशः। अवयवानां संयोग विशेषः यः वर्तते स एव संस्थान शब्देन विवक्षितः भवति। अवयवानां
समानत्वेपि यदि संयोगः भिन्नः भवति तदा भेदः प्रतीयते। एवं कल्पना कर्तुं शक्यते स्कन्धाभ्यां संलग्नौ संयुक्तौ यस्य हस्तौ भवतः स मनुष्यः भवति, किंतु तौ एव हस्तौ यदि कस्यचित् कटिप्रदेशे वाम पार्श्वे दक्षिण पार्श्वे कटिप्रदेशात् लम्बमानौ यदि तौ हस्तौ भवेताम् तदा स मनुष्यात् भिन्नः एव कश्चन भवेत्। यद्यपि यः मनुष्यः सोऽपि द्विभुजः एवं च कटिसंलग्न हस्तद्वयः यः प्राणी सोऽपि द्विभुजः, किंतु तत्र द्वयोः मध्ये भेदः भवति। तत्र भेदः अवयवकृतः नास्ति, हस्तरूपावयवकृतः भेदः नास्ति, अपितु संयोगकृतः वर्तते, सन्निवेशकृतः वर्तते। एकस्य हस्तयोः संयोगः स्कन्धयोः वर्तते, अपरस्य च कटिप्रदेशस्य वामपार्श्वे दक्षिणपार्श्वे च वर्तते। तो अवयवानां सन्निवेश विशेषः यः वर्तते, अवयवानां संयोगक्रमः यः वर्तते, स क्रमः संस्थानम् उच्यते। तर्हि रूपशब्देन नीलपीतादि रूपः वर्णः विवक्षितः, एवं च अत्र अवयवसन्निवेशः अंगप्रत्यंगविन्यासः विवक्षितः भवति। अवयवसन्निवेशेनैव आकारः निर्धार्यते। तर्हि एवं जातं कस्यचित् पदार्थस्य असाधारणी या वर्तते क्रिया, या क्रिया तस्मिन्नेव पदार्थे संभवति। एवं यस्य पदार्थस्य एव कश्चन वर्णः वर्तते असाधारणः, एवं संस्थानं च अवयवसन्निवेशश्च यः अवयवसन्निवेशः असाधारणः वर्तते तस्य एव वर्णनं स्वभावोक्तिः अस्ति। अत्र कस्यचन पदार्थस्य असाधारण धर्मवर्णनं स्वभावोक्तिः इति लक्षणं पर्यवसन्नं भवति। अत्र अलंकारस्य प्रस्तावात् चमत्कारित्वम् इति विशेषणं स्वयमेव प्राप्तं वर्तते। चमत्कारः तत्र भवति यत्र कवि प्रतिभा विषयत्वं भवति, अतः कवि प्रतिभा विषयत्वम् अपि अत्र असाधारण धर्मे स्वीकरणीयः। तो प्रतिभोल्लासितः प्रतिभा विषयीकृतः यत् किंचित् पदार्थनिष्ठः असाधारणः क्रियारूप लक्षणः धर्मः, तस्य धर्मस्य उक्तिः स्वभावोक्तिः वर्तते। यदि यह धर्मः कविना प्रतिभया साक्षात् क्रियते, असाधारणः धर्मः कस्यचित् पदार्थस्य तस्यैव वर्णनं स्वभावोक्ति भवति। किन्तु पदार्थ विशेषस्य यह धर्मः सर्वैः साक्षात्कृतः भवति, सर्वबुद्धिगोचरः भवति,
तस्य धर्मस्य असाधारणस्यापि तस्य धर्मस्य उक्तौ स्वभावोक्तिः तु भवति, किन्तु स्वभावोक्तिः अलङ्कारः न भवति। यथा केनचित् उच्यते गोरपत्यं बलीवर्दः। बलीवर्दः यः भवति स गोः सन्ततिः वर्तते। घासमत्ति मुखेन सः, स मुखेन घासं खादति। मूत्रं मुञ्चति शिश्नेन, एवं शिश्नेन मूत्रं मुञ्चति। और अपानेन तु गोमयम्, अपान द्वारा गोमयं मुञ्चति। अत्र कस्यचन वृषभस्य स्वभावस्य वर्णनम् अस्ति। वृषभः यः वर्तते स कस्यचन गोः अपत्यम् अस्ति, तो गोरपत्यत्वम् अपि तत्र वर्तते। एवं घासकर्मकम् अदनम् अपि वर्तते, मुखकर्णकम् घास कर्मकम् भक्षणम् अपि तत्र वर्तते। एवं च मूत्रमोचन शिश्न करणक मूत्रमोचन करणत्वम् मूत्रमोचन कर्तृत्वम् अपि तस्मिन् वर्तते। एवं गोमय त्यागः रूपः क्रियाधर्मः अपि तत्र अस्ति। तो अयमपि अत्र वृषभस्य ये धर्माः वर्णिताः ते असाधारणाः सन्ति। ते तत्र प्रायेण असाधारणाः सन्ति। तो गोः अपत्यत्वम् अत्र तु असाधारणः धर्मः। गोः अपत्यत्वम् तत्रैव तिष्ठति, किन्तु और अपानेन गोमयस्य मोचनम् एतदपि वृषभनिष्ठम् एव वर्तते, किन्तु शिश्नेन मूत्रत्यागः, मुखेन घासभक्षणम् पश्वन्तरेऽपि भवति। एवं अत्र द्वयोः असाधारणयोः धर्मयोः उक्तिः वर्तते। शेषाणां साधारणानां धर्माणाम् उक्तिः अस्ति। तो साधारण धर्म प्रतिपादन स्थले साधारण धर्म प्रतिपादनम् यत् वर्तते तत्तु स्वभावोक्तिः नास्ति। किंच अत्र गोरपत्यं बलीवर्दः इत्यत्र अपत्यत्वरूपः यः असाधारणः धर्मः प्रतिपादितः स सर्वबुद्धि विषयः वर्तते कि वृषभः गोः अपत्यं भवति। एवं अपानेन गोमय मोचनं करोति, गोमयं मुञ्चति इत्यपि गोमय त्याग रूपः अपि धर्मः सर्वबुद्धि गोचरः वर्तते, न तो कवि प्रतिभा मात्र गोचरीकृतः अयम् अस्ति। अतः अत्र एतादृशे स्थले स्वभावोक्तिः अलङ्कारः न स्वीकर्तुं शक्यते। तर्हि कवि प्रतिभायाः विषयः यः वर्तते असाधारणः यः वर्तते कस्यचित् पदार्थस्य क्रियारूपलक्षणः धर्मः, तस्य धर्मस्य उक्तिः वर्णनम् स्वभावोक्तिः अस्ति इति लक्षणस्य अर्थः। तत्र उदाहरणं दीयते। बाणभट्टस्य हर्षचरिते अश्वस्य असाधारणः कवि प्रतिभोल्लासितः स्वभावः अत्र वर्णितः अस्ति। श्लोकः वर्तते पश्चादङ्घ्रि प्रसार्यत् त्रिकनति विततं द्राघयित्वाङ्गमुच्चैः आसज्जाभुग्नकण्ठः मुखमुरसि सटां धूलिधूम्रां विधूय घासग्रासाभिलाषा दनवरत चलत् प्रोथतन्तुण्डः
तुरंगः मंदं शब्दायमानो विलिखति शयनादुत्थितः क्ष्मां खुरेण। अत्र अश्वस्य वर्णनम्। तुरंगः अश्वः यः वर्तते स विलिखति, विलेखनं करोति। किं विलिखति? तक्ष्मां पृथिवीं। प्रातः काले निद्रातः उत्थितः यः वर्तते तुरंगः स तुरंगः क्ष्मां खुरेण विलिखति। पृथिवीं स्वखुरेण स्वशफेन उत्कीरति, क्षुण्णां करोति। स्वखुरेण पृथिवीं लिखति। कीदृशः स वर्तते तुरंगः? तो शयनात् उत्थितः, निद्रातः यः जागरणं प्राप्तः अस्ति, तो शयनात् उत्थितः। पुनः मंदं मंदं शब्दायमानः, मंदं मंदं शब्दं कुर्वन्। शब्दे तस्य हेषा शब्दे मंदतायाः कारणं वर्तते। पूर्णरूपेण निद्रायाः अत्यागः, निद्रात्यागस्तु जातः किंतु पूर्णरूपेण निद्रा न त्यक्ता। अतः तस्य हेषा शब्दे भाषायां हिनहिना न इति यत् उच्यते, तो हेषा शब्दे मंदत्वं वर्तते। तो मंदं शब्दायमानः शब्द वैर कलहाभ्र करणेभ्यः शब्द वैर इत्यादि सूत्रेण अत्र करणे अर्थे क्यं प्रत्ययः भवति। तर्हि शब्दं कुर्वन्, मंदं मंदं शब्दं कुर्वन् तुरंगः। पुनः कीदृशः स तुरंगः वर्तते? तर्हि उच्यते घासग्रासाभिलाषात् अनवरत चलत प्रोत्तुण्डः। अनवरतम निरंतरम चलन अस्ति प्रोथः नासिका यस्मिन् तत अनवरत चलत प्रोथः। प्रोथ शब्दः यत्र अश्वस्य नासिकायाः कृते प्रयुक्तः वर्तते। प्रोथोऽश्वघोणाध्वगयोः। प्रोथ शब्दः अश्वघोणायाम् अश्वनासिकायां प्रयुज्यते। तर्हि पूर्वं बहुव्रीहि समासः भवति। अनवरतं निरंतरं चलन गतिमान वर्तते प्रोथः। यस्मिन् अथवा यस्य तत् वर्तते अनवरत चलत प्रोथम। एतादृशम अनवरत चलत प्रोथम तुंडम वर्तते, मुखम वर्तते यस्य सः अनवरत चलत प्रोथ तुंडः। अश्वस्य यत् तुंडम वर्तते, मुखम वर्तते, तस्मिन् मुखे या नासिका वर्तते, सा नासिका निरंतरं चलति, चलन्ती वर्तते। अनवरत चलत प्रोथम वर्तते तुंडम यस्य सः। एवं बहुव्रीहि गर्भः बहुव्रीहि समासः अत्र वर्तते। तो अनवरत चलत प्रोथ तुंडः। तो नासिका मुखे कथम चलन्ती वर्तते? तर्हि उच्यते घासग्रासाभिलाषात् उत्थितः यः अश्वः
असौ अश्वः बुभुक्षितः वर्तते, अतः घासम् अत्तुं स इच्छति, घासं जिघत्सति। अतः घासग्रासस्य तृणग्रासस्य अभिलाषात् वाञ्छया इच्छया अनवरतं निरन्तरं चलनयस्ति प्रोथः। अथवा प्रोथ इत्यनेन नासिका गृहीता, तो नासिकायां छिद्रद्वयं भवति, अतः छिद्रद्वयम् आश्रित्य द्विवचनेनापि विग्रहः कर्तुं शक्यते। घासग्रासाभिलाषात् अनवरतं निरन्तरं चलन्तौ स्तः, चञ्चलौ स्तः, प्रोथौ यस्मिन् वा एतादृशं तुण्डं यस्य वर्तते सः प्रोथतुण्डः। अन्यः अपि विग्रहः कृतः वर्तते, निरन्तरं चलन्तौ स्तः प्रोथतुण्डौ। अत्र ओष्ठाधरौ, प्रोथतुण्ड शब्देन ओष्ठाधरौ विवक्षितः इति अपि व्याख्यानं वर्तते। किन्तु अश्वस्य यत् चित्रं मानसे आगच्छति तत्र एवं प्रतीयते, मुखे नासिका या वर्तते, नासिका छिद्रे ये स्तः ते तत्र चञ्चले स्तः, नासिका चञ्चला अस्ति, यतो हि घासग्रासस्य अभिलाषः वर्तते। एवं अत्र अस्य पद्यस्य उत्तरार्धेन अश्वस्य शयनात् उत्थितस्य अश्वस्य आकारः वर्णितः, अवयवसन्निवेशः वर्णितः। कीदृशः स अश्वः, तो खुरेण पृथिवीं स लिखति। एवं तत्र नासिका चञ्चला वर्तते। एवं यह आकारः कीदृशः अस्ति तस्य अश्वस्य स वर्णितः। सहैव शब्दकरणं क्रियापि वर्णिता। एवं खुरेण भूमिलेखनम् अपि तस्य क्रिया एव वर्तते, स्वभावः वर्तते। पुनः पद्यस्य पूर्वार्धे क्रिया एव वर्ण्यते कि पश्चादंघ्रि प्रसार्य किं किं कृत्वा स अश्वः क्ष्मां लिखति तर्हि उच्यते पश्चादंघ्रि प्रसार्य। पश्चात् अंघ्रि यो स्तः, अंघ्रि शब्दः चरणवाचकः, अतः पश्चात् अंघ्रि। पश्चिमौ यौ चरणौ स्तः, तौ चरणौ स अश्वः पूर्वं प्रसारितवान्, अतः पश्चादंघ्रि प्रसार्य। पश्चिमयोः चरणयोः प्रसारणं तेन कृतं पूर्वं। पुनः किं कृतं, तो अंगं द्राघयित्वा दीर्घं करोति इति द्राघयति। अतः द्राघयित्वा उच्चैः अतिशयेन स्वकीयम् अंगं स दीर्घं करोति, दीर्घं कृतवान्। तो स्वकीयम् अंगम् उच्चैः अतिशयेन द्राघयित्वा दीर्घं कृत्वा कीदृशम् अंगम्, तत्त्रिकनति विततम्। त्रिकमिति पृष्ठवंशस्य नाम वर्तते। त्रिभिः अस्थिभिः घटितं यत् स्थानं तत्त्रिकं पृष्ठवंशः मेरुदण्डः इति वक्तुं शक्यते।
तो स तेन त्रिकम यत् वर्तते तस्य त्रिकस्य नतिः कृता नम्रता जाता तया त्रिकनत्या अंगम यत् वर्तते तत् विततं भवति विस्तीर्णं भवति। पृष्ठवंशस्य नम्रतया विततं विस्तीर्णं यत् वर्तते अंगम तादृशम् अंगम उच्चैः द्राघयित्वा दीर्घं कृत्वा पुनः किं कृत्वा तो उरसी मुखम आसज्य स्वकीये वक्षस्थले अग्रयोः द्वयोः पदयोः मध्ये मुखम आसज्य संयोज्य पुनः कीदृशः सः तो आभुग्न कंठः आसमन्तात् भुग्नः वर्तते वक्रः वर्तते कंठः यस्य स आभुग्न कंठः अश्वः उरसी मुखम आसज्य पुनश्च धूलिधूम्राया वर्तते धूलिभिः धूसराया वर्तते सटा सटा शब्दस्य अत्र स्कंध केशाः ये सन्ति स्कंध केशः यः वर्तते तम स्कंध केशं सटाः सटां विधूय कंपयित्वा एतादृशः यः अश्वः स भूमिं लिखति। एवं अत्र बाणभट्टेन कविना प्रातः काले शयनात् उत्थितस्य अश्वस्य संस्थानम् अवयव सन्निवेशः अपि वर्णितः तथा क्रिया अपि वर्णितम्। तो अवयव सन्निवेशः अपि अत्र रूप शब्देन विवक्षितः अस्ति। एवं वर्णः यः वर्तते पीतादिः सोऽपि विवक्षितः वर्तते। अतः अश्वः पूर्वं शयनात् उत्थितः भवति तदनन्तरं पश्चात् चरणौ यौ स्तः तौ चरणौ प्रसारयति तदनन्तरं त्रिकस्य नत्या तस्य अंगम विततं भवति तादृशम् अंगम स अतिशयेन दीर्घं करोति। एवं स्वकीयं कंठं वक्रं करोति स्वकीयं मुखं स्ववक्षस्थले संयोजयति। एवं धूलिभिः धूसरवर्णाया वर्तते सटा तां विधुनोति कंपयति। एवं प्रकारः असौ अश्वः पुनः प्रोथम नासिकां चालयति या मुखम अपि तस्य चंचलं वर्तते यतो हि तत्र घासभक्षणस्य अभिलाषः वर्तते। एवं मंदं शब्दं करोति। एवं अत्र अश्वगतः यः असाधारणः क्रियारूपः धर्मः वर्तते एवं अवयव सन्निवेश रूपः यः धर्मः यत् संस्थान रूपः यः धर्मः वर्तते तस्य अपि वर्णनं कृतम्। एवं धूलिधूम्राम् इत्यत्र तस्य अश्वस्य या सटा वर्तते तो सटायाः यः वर्णः वर्तते धूसर वर्णः
सोपि यत्र वर्णितः एवं अस्मिन् श्लोके स्वभावोक्तेः लक्षणं संगच्छते। अश्वस्य एतादृशः यः स्वभावः अत्र वर्णितः क्रिया रूपं च यत् वर्णितं तत् बाणभट्टेन स्वप्रतिभया साक्षात्कृतं। श्लोकलेखनात् प्राक् तस्य बाणभट्टस्य प्रतिभायाम् अश्वस्य एतादृशं स्वरूपं स्फुरितं तदेव यत्र उल्लिखितम्। एवं यत्र प्रतिभा विषयस्य प्रतिभया साक्षात्कृतस्य पदार्थ विशेष निष्ठस्य क्रियारूपस्य धर्मस्य नीलपीतादि वर्णरूपस्य धर्मस्य एवं च अवयव सन्निवेश रूपस्य धर्मस्य वर्णनं भवति तत्र स्वभावोक्तिः अलङ्कारः भवति। एवं स्वभावोक्तेः निरूपणम् अत्र मम्मटेन कृतं। विरोधालङ्कारस्तु दशधा विचारितः एव। एवं अद्य स्वभावोक्तेः निरूपणं विधाय विरम्यते।